अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। अटल जन्म जयन्त्यवसरे प्रधानमन्त्री नरेन्द्र मोदी अद्य खजुराहो इति स्थले केन बेतवा लिंक परियोजनायाः कुर्यात् शिलान्यासम्। अत्रान्तरे अटलवर्य स्मृतौ स्मारक प्रैषपत्रस्य पणकस्य अपि भवेत् प्रकाशनम्। पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य जयन्त्यवसरे देशः अद्य सुशासन दिवसं परिपालयति। प्रशासनं ग्रामं प्रति इति विषयेन समं परिपाल्यमानः अस्ति सुशासन दिवसः। तावत् देशम् आयोज्यन्ते अनेके कार्यक्रमाः। दिल्ली विधानसभा निर्वाचनार्थं कांग्रेस दलेन 26 प्रत्याशिनां प्रकाशिता द्वितीया सूचिः। जदयू इति दलेन कथितं राष्ट्रीय जनतांत्रिक संयुतिः सम्मिल्य स्पर्धिष्यते दिल्ली निर्वाचनम्। देशस्य उत्तरवर्ति भागेषु जायमानेन मन्दवृष्टिकारणेन शीतप्रकोपः प्रवर्धितः। कश्मीर हिमाचल प्रदेशयोः हिमपातः। शीतलहरीपरा संचेतना। तावत् अद्यापि अस्ति मन्दवृष्टेः संभावना। अधिविश्वम् अद्यास्ति क्रिसमस इति पर्वणः उत्साहः। गिरिजागृहेषु विशेषप्रार्थनायाः आयोजनं। राष्ट्रपतिना उपराष्ट्रपतिना च प्रदत्ताः शुभकामनाः। अथ वार्ताः विस्तरेण। देशः अद्य पूर्व प्रधानमन्त्रिणः भारतरत्न विभूषितस्य च अटल बिहारी वाजपेयी वर्यस्य जयन्तीम् आचरति। अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी सदैव अटल इत्याख्ये तदीये समाधिस्थले श्रद्धासुमनानि अर्पयेत्। ततः प्रधानमन्त्री मोदी संविधान सदनस्य केन्द्रीय परिसरे अटल बिहारी वाजपेयी वर्याय पुष्पाञ्जलिं समर्पयेत्। तत्रैव अद्य पंडित मदन मोहन मालवीय वर्यस्य अपि जन्मजयन्ती अस्ति। अत्रावसरे प्रधानमन्त्री मोदी संविधान सदनस्य केन्द्रीय परिसरे पंडित मदन मोहन मालवीय वर्याय पुष्पाञ्जलिं समर्पयेत्। तावत् पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य 100तमीं जन्मजयन्तीम् आलक्ष्य प्रधानमन्त्री नरेन्द्र मोदी अद्य खजुराहो इत्यत्र केन बेतवा नदी संयोजनपरायाः राष्ट्रीय परियोजनायाः आधारशिलां स्थापयेत्। एषा देशस्य प्रथमा नदी संयोजनसम्बद्धा परियोजना अस्ति। एतेन परियोजनामाध्यमेन मध्यप्रदेशोत्तरप्रदेशयोः अनेकेषु जनपदेषु जलसिञ्चनसुविधा प्राप्ता भविष्यति। एतदतिरिच्य प्रधानमन्त्री अटलवर्यस्य स्मृतौ अद्य स्मारक प्रैषपत्रस्य अथ पणकस्य अपि प्रकाशनं कुर्यात्। सममेव असौ अटल ग्राम सुशासन भवनानाम् आधारशिलाम् अपि स्थापयेत्। ध्येयं यत् एतानि भवनानि स्थानीयस्तरे सुशासनमवलम्ब्य ग्रामपञ्चायतगतानां कार्याणाम् अथ उत्तरदायित्वानां व्यावहारिकसञ्चालने महत्त्वपूर्णां भूमिकां निभालयिष्यन्ति। युगपदेव प्रधानमन्त्री मोदी मध्यप्रदेशस्य खण्डवा जनपदे ओंकारेश्वरे स्थापितायाः ओंकारेश्वर फ्लोटिंग सोलर इति परियोजनायाः अपि उद्घाटनं कुर्यात्। अद्य सुशासन दिवसः अस्ति। पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य जयन्ती सुशासन दिवसत्वेन आचर्यमाणा अस्ति। अत्रावसरे अद्य देशे अनेके कार्यक्रमाः आयोज्यमानाः सन्ति। सुशासन दिवसावसरे अद्य रक्षामन्त्री राजनाथ सिंह लखनऊ नगरस्य लोकभवने भारतरत्न विभूषितस्य अटल बिहारी वाजपेयी वर्यस्य प्रतिमायां श्रद्धासुमनांसि अर्पयेत्। तदनन्तरम् असौ लोकभवने आयोज्यमाने सुशासन दिवस कार्यक्रमे सम्मिलितः स्यात्। सममेव रक्षामन्त्री कुरियाघाट इति स्थले पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य प्रतिमायाः अनावरणमपि कुर्यात्। तत्रैव रक्षासचिवः राजेश कुमार सिंहः अद्य सुशासन दिवसावसरे राष्ट्रपर्व नामकस्य वेब फलकस्य अनुप्रयोगस्य एकस्य शुभारम्भं कुर्यात्। केन्द्रीयः रक्षामन्त्री राजनाथ सिंहः गतदिने लखनऊ इत्यत्र पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य जन्मनः 100 वर्षपूर्त्यवसरे अटल युव महाकुम्भस्य उद्घाटनसत्रे सम्मिलितः अभवत्।
तत्र असौ अटल बिहारी वाजपेयी वर्यं स्मृतवान् अथ उक्तवान् यत् वाजपेयी वर्यस्य अद्भुतः सरलभावः राजनीतिक्षेत्रे अनेकेभ्यः जनेभ्यः प्रेरणारूपः संवृत्तः। श्रद्धेय अटल बिहारी वाजपेयी जी के व्यक्तित्व और कर्तृत्व से मैं समझता हूं भारत ही नहीं बल्कि दुनिया के देशों के बहुत सारे लोग अच्छी तरह से परिचित हैं और विशेष रूप से लखनऊ के लोग तो अटल जी से काफ़ी हद तक परिचित हैं। हम लोग जानते हैं कि जहाँ पर वह एक विलक्षण प्रतिभा थी वहीं पर एक अद्भुत सरलता उनके व्यक्तित्व में स्वाभाविक रूप से हम सबको देखने को मिलती थी और मैं जानता हूं कि हिंदुस्तान के बहुत सारे नेताओं को उनका आशीर्वाद प्राप्त हुआ है और उनके मार्गदर्शन में ही उन्होंने एक अपनी शख्सियत भारत की राजनीति में बनाई है। एतस्मिन्नेव क्रमे ह्यः लखनऊ इत्यत्र आयोजिते अटल युव महाकुंभे कार्यक्रमं सम्बोधयन् उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अवदत् यत् युवकुंभः अटलवर्यस्य संस्मरणानि अद्यतनानि कर्तुं माध्यमः अस्ति। मैं धन्यवाद देता हूं यहां के जनप्रतिनिधियों को जिन्होंने सरदार अटल जी की स्मृति को जीवंत बनाए रखने के लिए सभी संस्थाओं को एक मंच देकर के लखनऊ और देश के अंदर शताब्दी महोत्सव के कार्यक्रम को एक नई ऊंचाई दी है। आपका यह युवा कुंभ उन स्मृतियों को ताजा कर रहा है जो भारत की सनातन धर्म की परंपरा में कुंभ के आयोजन के साथ जुड़ती है। प्रधानमंत्री नरेंद्र मोदी गतदिने नीति आयोगे अर्थशास्त्रिभिः सह अर्थसंकल्पनासत्रात् पूर्वं चर्चां विहितवान्। तत्र आर्थिकविकासविषये अथ अर्थसंकल्पनासम्बद्धेषु विविधप्रकरणेषु मन्थनम् अभवत्। अर्थसंकल्पनासत्रात् पूर्वम् एतत् उपवेशनं महत्त्वपूर्णं भवति। तत्र च उपवेशने वित्तमन्त्री, प्रधानमन्त्रिणः प्रधानसचिवः अथ प्रसिद्धाः अर्थशास्त्रिणः सम्मिलिताः अभवन्। चर्चावधौ प्रधानमन्त्री उक्तवान् यत् 47-अधिक-20सहस्रतमवर्षपर्यन्तं भारतं विकसितं कर्तुं लोकानां चिन्तने परिष्करणम् आवश्यकम्। एतस्मिन् उपवेशने विशेषज्ञैः वैश्विकसमाह्वानानि समाकर्तुम् अनेकेषु प्रकरणेषु स्वाभिप्रायाः अपि प्रकटिताः। विशिष्य वृत्तिक्षेत्रसंवर्धनार्थं शिक्षा, कृष्यादिक्षेत्रेषु संभावनाः संवर्धनार्थं च तत्र विमर्शः जातः। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य नवत्वेन संघटितानां 10,000-संख्याकानां बहुउद्देशीय प्राथमिक कृषि ऋण समितीनां दुग्ध संग्रहण मत्स्य सहकारी समितीनां च उद्घाटनं कुर्यात्। अत्रान्तरे आयोज्यमाने कार्यक्रमे केन्द्रीय मत्स्य पालन पशुपालन डेयरी मंत्री राजीव रंजनः अपि उपस्थितः स्यात्। एषः उपक्रमः सहकार से समृद्धि इति दृष्टिकोणदिशि एकः बृहत्तमः पदक्रमः अस्ति। अवधेयं यत् एतस्य उपक्रमस्य उद्देश्यं 5 वर्षेषु देशस्य समेषु पञ्चायतेषु ग्रामेषु अपि नवानां बहुउद्देशीय मत्स्यादि सहकारी समितीनां स्थापनमस्ति। उपराष्ट्रपतिः जगदीप धनखड़वर्यः अद्य प्रभृति तेलंगाना प्रवासं कुर्यात्। स्वीययात्रावधौ उपराष्ट्रपतिः मेडक अथ हैदराबाद इत्येतयोः स्थानयोः यात्रां कुर्यात्। उपराष्ट्रपतिः मेडक जनपदस्य तुनिकी इत्यत्र भारतीय कृष्यनुसन्धान परिषद कृषिविज्ञानकेन्द्रे प्राकृतिक जैविक कृषक शिखर सम्मेलने मुख्यातिथिरूपेण कार्यक्रमस्य अध्यक्षतां कुर्यात्। एतत् सम्मेलनं कृषि, जैविक कृषि, कृषक कल्याण सम्बद्धेभ्यः महत्त्वपूर्णविषयेभ्यः चर्चायाः मञ्चत्वेन भवेत्। उपराष्ट्रपतेः एषः प्रवासः तेलंगानाराज्ये जैविककृषेः संवर्धनदृशा महत्त्वपूर्णः कथ्यमानः अस्ति। दिल्ली विधानसभा निर्वाचनार्थं कांग्रेस दलेन 26 प्रत्याशिनाम समन्विता स्वीया द्वितीया सूचिः प्रकाशिता। एतदनु नवदिल्ली आसनात् संदीप दीक्षितः निर्वाचनं स्पर्धिष्यते। तावत् दलेन साम्प्रतं यावत् 47 प्रत्याशिनां नामोद्घोषणं कृतमस्ति।
नवदिल्ल्याम् अद्य राष्ट्रियजनतान्त्रिकसंयुतिदलस्य समेषां नेतॄणां मन्त्रणा आयोजिता स्यात्। अत्रान्तरे बाबासाहेब आम्बेडकर विवादप्रकरणम् अथ वन नेशन वन इलेक्शन इति विषयम् अवलम्ब्य संघटिते समितिविषये चर्चायाः सम्भावना अस्ति। सहैव अत्र उपवेशने आगामिने दिल्ली विधानसभा निर्वाचनविषये अपि चर्चा भवेत् इति अनुमीयते। सूचनानुसारम् एषा मन्त्रणा भाजपादलस्य अध्यक्षस्य JP नड्डा इत्येतस्य गृहे आयोजिता भवेत्। पञ्चराज्येषु नूतनानां राज्यपालानां नियुक्तेः उद्घोषणा अभवत्। एतानि पञ्चराज्यानि बिहार, केरल, मणिपुर, मिजोरम, ओडिशा इत्येतानि सन्ति। आरिफ मोहम्मद खान वर्यः बिहारराज्यस्य राज्यपालः नियुक्तः जातः। डॉक्टर राजेन्द्र विश्वनाथ हार्लेकर वर्यः केरलराज्यस्य राज्यपालत्वेन नियुक्तः। अजय कुमार भल्लाः मणिपुरराज्ये राज्यपालः भवेत्। जनरल VK सिंहः मिजोरम राज्ये राज्यपालदायित्वं सम्भालयेत्। अथ डॉक्टर हरिबाबू कम्भमपतिः च ओडिशा राज्ये राज्यपालः भवेत्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।